राम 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 सुप्रभातं सर्वेषाम्। अद्य एकलव्यस्य गुरुभक्तिः इति पाठं पश्यामः। ततः पूर्वं प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। हार्दं स्वागतम्। एतावत् नवसु कक्ष्यासु वयं चतुरान् पाठान् पठितवन्तः। एवमेव शब्दरूपाणि धातुरूपाणि च अस्माभिः अभ्यस्तानि। अद्य तत्र इतोपि अन्यान् शब्दान् अपि वयम् अन्यान् शब्दरूपाणि धातुरूपाणि च पठामः। ये वक्तुमिच्छन्ति हस्तमुत्तोलयन्तु। विजय महोदय। नमस्ते भगिनी। नमस्ते। ऋकारान्तः पुल्लिङ्गः धातृशब्दः। ऋकारान्तः पुल्लिङ्गः धातुशब्दः। धाता धातारौ धातारः। धाता धातारौ धातारः। हे धाता अस्तु धाता द्विवारं। धाता ओके ओके। हे धातः हे धातारौ हे धातारः। हे धातः हे धातारौ हे धातारः। धातारं धातारौ धातॄन्। धातारं धातारौ धातॄन्। धात्रा धातृभ्यां धातृभिः। धात्रा धातृभ्यां धातृभिः। धात्रे धातृभ्यां धातृभ्यः। धात्रे धातृभ्यां धातृभ्यः। धातुः धातृभ्यां धातृभ्यः। धातुः धातृभ्यां धातृभ्यः। धातुः धात्रोः धातॄणाम्। धातुः धात्रोः धातॄणाम्। धातरि धात्रोः धातृषु। धातरि धात्रोः धातृषु। धन्यवादः महोदय। धन्यवादः। अग्रे श्रीनिवासन महोदय। ऋकारान्तः पुल्लिङ्गः पितृशब्दः। ऋकारान्तः पुल्लिङ्गः पितृशब्दः। पिता पितरौ पितरः। पिता पितरौ पितरः। हे पितः हे पितरौ हे पितरः। हे पितः हे पितरौ हे पितरः। पितरं पितरौ पितॄन्। पितरं पितरौ पितॄन्। पित्रा पितृभ्यां पितृभिः। पित्रा पितृभ्यां पितृभिः। पित्रे पितृभ्यां पितृभ्यः। पित्रे पितृभ्यां पितृभ्यः। पितुः पितृभ्यां पितृभ्यः। पितुः पितृभ्यां पितृभ्यः। पितुः पित्रोः पितॄणाम्। पितुः पित्रोः पितॄणां। पितरि पित्रोः पितृषु। पितरो पितरि पित्रोः पितृषु। धन्यवादः महोदय। So if we observe here the difference between dhatru and pitru shabda. So in prathama vibhakti pita pitarau pitaraha. So there is no dirgha in takara. So while in dhatru shabda dhata dhatarau dhataraha, here the takara becomes dirgha akara. Dhata dhatarau dhataraha iti dirghah bhavati. Pitru shabde पितरौ इति ह्रस्वः एव भवति। एतत् स्मरन्तु। अन्यत्र रूपाणि किञ्चित् सदृशानि एव सन्ति। नेक्स्ट प्रकाश मोहिनी भगिनी।
राम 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 Yeah. ऋकारान्तस्त्रीलिङ्गः मातृशब्दः ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः माता मातरौ मातरः माता मातरौ मातरः हे मातः हे मातरौ हे मातरः हे मातः हे मातरौ हे मातरः मातरं मातरौ मातृः मातरं मातरौ मातृः मात्रा मातृभ्यां मातृभिः मात्रा मातृभ्यां मातृभिः मात्रे मातृभ्यां मातृभ्यः मात्रे मातृभ्यां मातृभ्यः मातुः मातृभ्यां मातृभ्यः मातुः मातृभ्यां मातृभ्यः मातुः मात्रोः मातॄणां मातुः मात्रोः मातॄणां मातरि मात्रोः मातृषु मातृमात्रोः मातृषु धन्यवादः भगिनी अग्रे धातुरूपाणि पठामः तत्र अद्य आत्मनेपद धातोः वन्द् इति धातोः रूपाणि वयं पूर्वं पठितवन्तः अद्य तस्य पुनरावर्तनं कुर्मः पद्मावती भगिनी राम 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 वन्द् धातोः लट्लकार आत्मनेपदरूपाणि वन्द् धातोः लट्लकार आत्मनेपदरूपाणि वन्दते वन्देते वन्दन्ते वन्दते वन्देते वन्दन्ते वन्दसे वन्देथे वन्दध्वे वन्दसे वन्देथे वन्दध्वे वन्दे वन्दावहे वन्दामहे वन्दे वन्दावहे वन्दामहे अग्रिममपि भगिनि वन्द् धातोः लृट्लकार आत्मनेपदरूपाणि वन्द् धातोः लृट्लकार आत्मनेपदरूपाणि वन्दिष्यते वन्दिष्येते वन्दिष्यन्ते वन्दिष्यते वन्दिष्येते वन्दिष्यन्ते वन्दिष्यसे वन्दिष्येथे वन्दिष्यध्वे वन्दिष्यसे वन्दिष्येथे वन्दिष्यद्वे वन्दिष्ये वन्दिष्यावहे वन्दिष्यामहे वन्दिष्ये वन्दिष्यावहे वन्दिष्यामहे धन्यवादाः धन्यवादः अग्रे यामिनी भगिनी यामिनी भगिनी अस्तु अनन्तरम् अवकाशं कल्पयामि अर्चना अशोक राम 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 Can you hear me? वन्द् धातोः लोट्लकार आत्मनेपदरूपाणि वन्द् धातोः लोट्लकार आत्मनेपदरूपाणि वन्दतां वन्देतां वन्दन्तां वन्दतां वन्देतां वन्दन्तां वन्दस्व वन्देथां वन्दध्वं वन्दस्व वन्देथां वन्दध्वं वन्दै वन्दावहै वन्दामहै वन्दै वन्दावहै वन्दामहै नेक्स्ट वन आल्सो वन्द् धातोः लङ्लकार आत्मनेपदरूपाणि वन्द् धातोः लङ्लकार आत्मनेपदरूपाणि
अवन्दत अवन्देताम् अवन्दन्त अवन्दत अवन्देताम् अवन्दन्त अवन्दथाः अवन्देथाम् अवन्दध्वम् अवन्दथाः अवन्देथाम् अवन्दध्वम् अवन्दे अवन्दावहि अवन्दामहि अवन्दे अवन्दावहि अवन्दामहि। धन्यवादाः। नेक्स्ट यामिनी भगिनी। राम राम राम। राम राम राम। वन्द् धातोः विधिलिङ्लकार आत्मनेपदरूपाणि वन्द् धातोः विधिलिङ् लकार आत्मनेपदरूपाणि वन्देत वन्देयातां वन्देरन् वन्देत वन्देयातां वन्देरन् वन्देथाः वन्देयाथां वन्देध्वम् वन्देताः वन्देयातां वन्देध्वम् वन्देय वन्देवहि वन्देमहि वन्देय वन्देवहि वन्देमहि। नेक्स्ट वन अशुधातुः। भगिनी यू कैन कंटिन्यू। अस्तु। अशुधातोः लट् लकार परस्मैपदरूपाणि अशुधातोः लट् लकार परस्मैपदरूपाणि अश्नाति अश्नीतः अश्नन्ति अश्नाति अश्नीतः अश्नन्ति अश्नासि अश्नीथः अश्नीथ अश्नासि अश्नीतः अश्नीत अश्नामि अश्नीवः अश्नीमः अश्नामि अश्नीवः अश्नीमः। धन्यवादः भगिनी। धन्यवादः। So in the last lesson पक्षि शुकयोः कथां वयं ज्ञातवन्तः। तत्र अशुधातुः बहुत्र अस्माभिः श्रुतं वर्तते। तस्य रूपाणि कथं भवन्ति इत्यपि अग्रिमलकारेषु कथं भवति इति पश्यामः। दिविजा भगिनी। नमस्ते। नमस्ते। अशुधातोः लृट् लकार परस्मैपदरूपाणि अश्धातोः लृट् लकार परस्मैपदरूपाणि अशिष्यति अशिष्यथ अशिष्यति अशिष्यतः अशिष्यन्ति अशिष्यति अशिष्यतः अशिष्यन्ति अशिष्यसि अशिष्यथः अशिष्यथ अशिष्य अशिष्यसि अशिष्यथः अशिष्यथ अशिष्यामि अशिष्यावः अशिष्यामः अशिष्यामि अशिष्यावः अशिष्यामः। अग्रे अशुधातोः लोट् लकार परस्मैपदरूपाणि अश्धातोः लोट् लकार परस्मैपदरूपाणि अश्नातु अश्नीतात् अश्नीताम् अश्नन्तु अश्नातु अश्नीतात् अश्नीताम् अश्नन्तु अशान अश्नीतात् अश्नीतम् अश्नीत अशान अश्नीतात् अश्नीतम् अश्नीत अश्नानि अश्नाव अश्नाम अश्नानि अश्नाव अश्नाम। धन्यवादः। धन्यवादः। नेक्स्ट अमिता भार्गव भगिनी। अशुधातोः लङ् लकार परस्मैपदरूपाणि धातोः लङ् लकार परस्मैपदरूपाणि आश्नात् आश्नीताम् आश्नन् आश्नात् आश्नीताम् आश्नन् आश्नाः आश्नीतम् आश्नीत आश्नाः आश्नीतम् आश्नीत आश्नाम् आश्नीव आश्नीम आश्नाम् आश्नीव
आश्नीम अग्रिममपि अशुधातोः विधिलिङ्लकारपरस्मैपदरूपाणि अश्धातोः विधिलिङ्लकार परस्मैपदरूपाणि अश्नीयात् अश्नीयाताम् अश्नीयुः अश्नीयात् अश्नीयाताम् अश्नीयुः अश्नीयाः अश्नीयातम् अश्नीयात अश्नीयाः अश्नीयातम् अश्नीयात अश्नीयाम् अश्नीयाव अश्नीयाम अश्नीयाम् अश्नीयाव अश्नीयाम। धन्यवादः भगिनी। एवम् अशुधातोः रूपाणि वयं ज्ञातवन्तः। अग्रे एकलव्यस्य गुरुभक्तिः इति पञ्चमः पाठः। एषः अथवा अत्र अस्मिन् पाठे विद्यमानकथा अस्माभिः ज्ञातपूर्वा एव, तथापि संस्कृते कथं भवति इति संस्कृतेन कथां वयं ज्ञास्यामः। एकलव्यस्य गुरुभक्तिः। आसीत् द्रोणो नाम प्रथितो धनुर्वेदाचार्यः। अत्र संस्कृतस्य वैशिष्ट्यम् एवमस्ति, किं क्रियापदम् अन्ते एव भवेदिति नियमः नास्ति। यत्र कुत्रापि स्थापयामः चेदपि तत्र यः अर्थः, वाक्यस्य यः अर्थः विवक्षितः सः अर्थः तत्र भवति। अत्र आसीत् इति आदौ एव किमस्ति, क्रियापदम् अस्ति। द्रोणः इति तु कर्तृपदम् अस्ति। अतः क्रियापदम् अन्ते एव, वाक्यस्य अन्ते एव भवितव्यम् इति नियमः नास्ति। आसीत् द्रोणो नाम प्रथितो धनुर्वेदाचार्यः। द्रोणः नाम, अत्रापि किम्, अत्र विसर्गसन्धिः भवति। प्रथितो इत्यत्रापि विसर्गसन्धिः अस्ति। यदा विभागं कुर्मः देन् प्रथितः, प्रसिद्धः, फेमस् इति अर्थः। धनुर्वेदाचार्यः, यः धनुर्वेदं बिल्विद्यां शिक्षयति सः धनुर्वेदाचार्यः इति कथ्यते। कदाचित् तस्य धनुर्वेदकौशलं समीक्ष्य कुरुकुलपितामहः भीष्मः तं स्वनगरम् आनयत्। कदाचित् एवं कस्मिंश्चित् दिने भीष्मपितामहः, सः कः अस्ति, कुरुकुलपितामहः, कुरुवंशस्य पितामहः अस्ति। सः किं करोति, एतस्य द्रोणाचार्यस्य धनुर्वेदकौशलं दृष्ट्वा, समीक्ष्य इत्युक्ते सम्यक् दृष्ट्वा, सम् इति उपसर्गः, ईक्ष् दर्शने इति धातुः, समीक्ष्य कुरुकुलपितामहः भीष्मः तं स्वनगरम् आनयत्। स्वनगरं हस्तिनापुरं प्रति आनयत्। स्वपौत्रान् कौरवपाण्डवान् तस्य शिष्यान् चकार च। चकार इत्युक्ते कृतवान्, डुक्रिङ्करणे धातुः अत्र। स्वपौत्रान्, पौत्राः के सन्ति, कौरवाः पाण्डवाः इति ये प्रसिद्धाः, तान् सर्वान् किं कृतवान्, तस्य शिष्यान्, तस्य भवान् एतान् मम पौत्रान् पाठयतु इति तस्य शिष्यान् सः कृतवान् च। स च द्रोणः, सः किं करोति, द्रोणः तान् विद्यायां परिणतान् अकरोत्। सर्वान् अपि सः पाठयति, विद्यागुरुः अस्ति। इदानीं सः यां यां विद्यां जानाति तां विद्यां सः
स्वशिष्येभ्यः पाठयति अथवा प्रयच्छति। गुरुः अर्जुनस्य धनुर्वेदे परमं प्रावीण्यं वीक्ष्य, गुरुः द्रोणः, द्रोणाचार्यः, अर्जुनः किं कथमासीत्, कस्यां विद्यायां सः प्रावीण्यं प्राप्तवान् इति चेत् धनुर्वेदे, बिल्विद्यायां सः उत्तमः आसीत्। अतः तस्य प्रावीण्यं वीक्ष्य दृष्ट्वा किं वदति, अतितरां प्रीतः अवदच्च, बहु सन्तुष्टः, ओ कश्चन अस्ति मम शिष्येषु कश्चन बिल्विद्यायां प्रवीणः भविष्यति इति मनसि एव सन्तोषम् अनुभूय किं वदति, अर्जुन त्वां लोकोत्तरं धनुर्धरं करिष्यामि इति। भवन्तं किं करोमि, लोके एव, in this world only you will become famous, तथा अहं भवन्तं धनुर्वेदं पाठयामि इति सः वदति। अतः करिष्यामि भविष्यत्कालम् एव सूचयति। अत्र आसीत् इति असधातुः, असधातुः द्रोणः अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्ति एकवचनं। क्रियापदमस्ति लङ्लकारः। अत्र प्रथमा विभक्ति एकवचनं। नाम नामनि नामानि इति, नाम इत्यपि नामन् शब्दः, प्रथमा विभक्ति एकवचनम्। अत्र सर्वत्र प्रथितः, धनुर्वेदाचार्यः इत्यत्रापि सर्वत्र प्रथमा विभक्ति एकवचनम् अस्ति। कदाचित् तस्य इति तत्शब्दस्य षष्ठी विभक्ति एकवचनं। धनुर्वेदकौशलम् इति, धनुर्वेदकौशल इति शब्दः भवति, तत्र द्वितीया एकवचनं भवति। समीक्ष्य इति ल्यप् प्रत्ययः। किमर्थं, सम् इति उपसर्गः अस्ति, सम् इति उपसर्गः, अतः अत्र ल्यप् प्रत्ययः भवति। ईक्ष् दर्शने इति धातुः, सम् इति उपसर्गः अस्ति इति कारणतः ल्यप् प्रत्ययः भवति। कुरुकुलपितामहः भीष्मः इति प्रथमा विभक्ति एकवचनं, भीष्मः इत्यपि प्रथमा विभक्ति एकवचनं। तम् इति द्वितीया विभक्ति एकवचनं। स्वनगरम् आनयत्, नयति इति लट्लकाररूपम्, आनयत् इति लङ्लकाररूपम् अस्ति। स्वपौत्रान् कौरवपाण्डवान्, शिष्यान्, इदं सर्वं द्वितीया विभक्ति बहुवचनं। रामं रामौ रामान् इति यथा वयं शब्दं ज्ञातवन्तः, तथा अत्र सर्वत्र द्वितीया विभक्ति बहुवचनं। पौत्रं पौत्रं पौत्रौ पौत्रान् इतिवत्। तस्य इति षष्ठी विभक्ति एकवचनं। शिष्यान् इति डुक्रिङ्करणे धातुः, अत्र डुक्रिङ्करणे धातुः चकार चक्रतुः चक्रुः इति रूपाणि भवन्ति, तत्र लिट्लकारः भवति। ततः स च सः इति किं भवति, तच्छब्दः प्रथमा विभक्ति एकवचनं, द्रोणः समानं, च इति अव्ययं भवति। तान् तच्छब्दः द्वितीया विभक्ति बहुवचनं। विद्यायाम् इति अस्ति, विद्यायाम् इति आकारान्त स्त्रीलिङ्गशब्दः, सप्तमी एकवचनं, विद्यायाम् इति सप्तमी एकवचनं। परिणतान्, तान् इतिवत् परिणतान् द्वितीया विभक्ति बहुवचनं। अकरोत् क्री धातुः लङ्लकार रूपं, प्रथमा विभक्ति प्रथमपुरुषः एकवचनं। प्रथमपुरुषः एकवचनम्। अत्र गुरुः प्रथमा विभक्ति एकवचनम्, अर्जुनस्य इति षष्ठी विभक्ति एकवचनं। धनुर्वेदे अत्र सप्तमी एकवचनं। परमं
प्रावीण्यं वीक्ष्य परमं प्रावीण्यमिति द्वितीया एकवचनं वीक्ष्य वि इति उपसर्गः ईक्ष दर्शने इति धातुः वीक्ष्य इति ल्यप् प्रत्ययः अतितरां प्रीतः प्रीतः प्रथमा विभक्ति एकवचनम् अवदत् ब्रूयि व्यक्तायां वाचि इति धातुः तत्र लङ्लकार प्रथमपुरुष एकवचनरूपम् अवदत् इति त्वां त्वं युवां यूयं युष्मत् शब्दः त्वां द्वितीया विभक्ति एकवचनम् अर्जुन इति सम्बोधनमस्ति लोकोत्तरं धनुर्धरम् इति द्वितीया विभक्ति एकवचनं करिष्यामि लृट् लकार प्रथमपुरुष उत्तमपुरुष एकवचनं करिष्यामि करिष्यति इति प्रथमपुरुष एकवचनं करिष्यामि अहं करिष्यामि इति उत्तमपुरुष एकवचनम् एवम् आहत्य किं भवति यदि आङ्ग्ले ये केपि इच्छन्ति चेत् तत्र आङ्ग्लभावः एवमस्ति आसीत् द्रोणो नाम प्रथितो धनुर्वेदाचार्यः देर् वास् अ फेमस् टीचर् इन् आर्चरी धनुर्वेदं बिल्विद्या इति यद्वदामः धनुर्विद्या इति आर्चरी बै नेम् द्रोण once he was seen by once seeing his excellence tasya dhanurveda kaushalam excellence in archery the grandfather of kurukula pitamaha bhishma the grandfather of kuru vamsha bhishma brought him to the city tatah kim karoti he made his all grandsons as his disciples तदा स च द्रोणः तान् विद्यायां परिणतान् अकरोत् then Drona made them experts in knowledge ततः किं करोति सः तस्य अर्जुनस्य धनुर्वेदं बिल्विद्यां दृष्ट्वा परमप्रीतः किं वदति having seen Arjuna's expert famous in archery he said that I will make you Arjuna tvam lokottaram dhanurdharam karishyami iti I will make you the best archer in this world iti sah kim vadati Arjunam prati vachanam dadati tatah agre kim bhavati iti pashyamah द्रोणस्य कौशलं श्रुत्वा बहवो राजपुत्राः अस्त्राभ्यासाय तत्रागताः द्रोणस्य षष्ठी विभक्ति एकवचनं कौशलं श्रुत्वा द्वितीया विभक्ति एकवचनं श्रुत्वा इत्यत्र त्वा प्रत्ययः श्रु इति धातुः त्वा प्रत्ययः भवति बहवः राजपुत्राः बहवः इति किं बहुवचनरूपं प्रथमा विभक्ति बहुवचनरूपं राजपुत्राः इति अपि राजपुत्रशब्दः राजपुत्राः प्रथमा विभक्ति बहुवचनम् अस्त्राभ्यासाय अत्र इदानीं यथा आरोग्याय अहं फलं खादामि औषधं स्वीकरोमि इति तत्र चतुर्थी विभक्तिः भवति अत्रापि कस्यचित् कार्यस्य कृते यदा वाक्यं प्रयोगं कुर्मः तदानीं चतुर्थी विभक्तिः भवति अतः अत्रापि अस्त्राभ्यासाय इति चतुर्थी विभक्तिः तत्र आगताः तत्र समागताः आगताः हिरण्यधनुषः निषादराजस्य पुत्रः एकलव्योऽपि द्रोणसमीपम् आगतः अत्र हिरण्यधनुष इति शब्दः शकारान्तशब्दः हिरण्यधनुषः निषादराजस्य पुत्रः कः एकलव्यः सः अपि द्रोणस्य समीपम्
आगच्छति। एकलव्योऽपि इति किमस्ति? पूर्वरूपसन्धिः। एकलव्योऽपि इति पूर्वरूपसन्धिः। द्रोणस्य समीपं सः अपि आगच्छति। किं भवति? आफ्टर् हियरिङ्ग् Drona's expertise in many vidya, all the other princes, Rajakumaras, princes came to learn Astrabhyasa, to learn archery or any other Malla Yuddha, whatever. They came to learn Vidya from Drona. So, among them, Ekalavya is son of Nishadaha. Nishadaha nama Vyadhaha iti arthaha. Nishada Rajasya, hunter, son of hunter king, Hiranyadhanush. Nishada Rajasya nama Hiranyadhanuhu iti. His son also came to Drona. Tada Dronaha Nishada Kumaram एकलव्यं शिक्षयितुम् अनिच्छन् अवदत्। द्रोणः किं कर्तुं न इष्टवान्? निषादकुमारं, हण्टर् किङ्ग् तस्य पुत्रः यः एकलव्यः अस्ति तं पाठयितुं, बिल्विद्यां पाठयितुं सः न इष्टवान्, न इच्छति स्म। अतः किं वदति? एकलव्य, त्वं मम शिष्योऽसि, स्वगृहे एव अस्त्रविद्यां शिक्षस्व, शरप्रयोगे बलवत्तरो भविष्यसि इति। तस्मै राजपुत्रान् एव सः पाठयितुम् इच्छति स्म, परन्तु एकलव्यं सः पाठयितुं न इच्छति. He was unwilling to teach Ekalavya. So he said, you are my disciple, you can learn archery, Bilvidya, in your own house itself. So, by learning in your own home, you will become an expert in Dhanurveda or using Sharaprayoga, using the arrows iti saha vadati. Ekalavyah kim karoti tadanim? Ekalavyastु द्रोणस्य पादौ शिरसि कृत्वा स्वभवनम् आगतः. शिरसि कृत्वा इत्युक्ते सः द्रोणं नमस्कृत्य गृहम् आगच्छति इति. एकलव्य saluted Drona's feet and came to his house इति. द्रोणाचार्यं नमस्कृत्य सः कुत्र? स्वगृहम् आगच्छति. स्वगृहम् आगत्य किं करोति सः? तत्र द्रोणस्य मृण्मयीं प्रतिमां विधाय तां मूर्तिं सदा पूजयन् स्वयमेव अस्त्रविद्याम् अशिक्षत. किं कृतवान्? आदौ द्रोणस्य मूर्तिं करोति. कथं, केन करोति मूर्तिं? मृत्तिकया. मृत्तिकया सः द्रोणस्य मूर्तिं, प्रतिमां निर्माति. He made clay statue of Drona and he was worshipping that murti always, and he was learning in front of that murti. Katham? Swayameva he learnt archery by himself itself. Katham? Tatra गुरुः उक्तवान् आसीत्. द्रोणः उक्तवान्, स्वगृहे एव स्थित्वा भवान् अस्त्राभ्यासं करोतु इति सः उक्तवान्. अतः गुरुवाक्ये तस्य विश्वासः आसीत्. अतः सः स्वयं अस्त्राभ्यासं पठितुं समर्थः भविष्यति. अचिरादेव अस्त्रविद्यायां प्रावीण्यम् अलभत. अचिरादेव, शीघ्रम्, अचिराद् इत्यत्र शीघ्रम् इति अर्थः. शीघ्रमेव सः अस्त्रविद्यायाम्, in archery, अस्त्रविद्यायां he became expert in अस्त्रविद्या. ततः किं भवति? एकदा द्रोणस्य आज्ञया सवर्णदीर्घसन्धिः. एकदा द्रोणस्याज्ञया कौरवपाण्डवाः
मृगयां कर्तुं वनम् अगच्छन्. मृगया इत्युक्ते हण्टिङ्ग् इति अर्थः. मृगयां फार् हण्टिङ्ग्. किं जातम् एकदा? once by the order of Drona, all the Kauravas and Pandavas went to forest for hunting. तेषु मृगयां कुर्वत्सु कश्चित् सारमेयः अपरिचितम् एकलव्यं दृष्ट्वा अभषत्. तत्र सारमेयः शुनकः, डाग् इति अर्थः. कश्चित् सारमेयः. यदा एते कौरवाः पाण्डवाः च मृगयां कर्तुं यदा वनं गतवन्तः, तदा एवं मृगयां ये कुर्वन्तः आसन् तान् दृष्ट्वा, तेषु कं दृष्ट्वा? एकलव्यं दृष्ट्वा सः शब्दं करोति. शुनकस्य बार्किङ्ग् इति यत् आङ्ग्लभाषया उच्यते, तस्य संस्कृतपदं भवति भषति इति. अतः अभषत् शब्दम् अकरोत् इति अर्थः. एकलव्यः कीदृशः आसीत्? अपरिचितः आसीत्. He was not familiar. So after seeing Ekalavya, the dog started barking. तदा किं भवति? शब्दं सः शृणोति. शब्दं श्रुत्वा सः भषणम् आरम्भं करोति. अनुपदमेव सः भषतशुनो मुखे सप्तशरान् अपूरयत्. अनुपदमेव अनुक्षणं सः किं करोति? भषतशुनः मुखे. अत्र भषतशुनः, शुनः इति नकारान्तः पुल्लिङ्गशब्दः, श्वन् इति शब्दः. तत्र शुनः इति षष्ठीविभक्ति एकवचनरूपम्. अतः भषतः इति, भषत् इति अत्र किं भषन् इति शत्रुप्रत्ययः भवति. भषतः इति षष्ठीविभक्ति एकवचनम्. अनुपदमेव, immediately what he did, he filled the barking dog's mouth with 7 arrows. सप्तशरान्. मुखे किं करोति? सप्तशरान् सः पूरयति. इत्युक्ते बाणप्रयोगं कृत्वा सः शुनः मुखे सप्तशरान् प्रेषयति. सः श्वा शरपूर्णास्यः अर्जुनसमीपम् आगच्छत्. सः शुनकः किं करोति? इदानीं कथमस्ति? सः सप्तशरैः तस्य मुखम् इदानीं पूरितमस्ति. तस्य विमोचनार्थं सः अर्जुनस्य समीपम् आगच्छति. So the dog, filled with the arrows in its mouth, he came near Arjuna. Satu tam vilokya vismitah tam sharamochana praveenam अन्विष्यन् भ्रातृभिः सह आगत्य अविरतं शरान् प्रयुञ्जानम् एकलव्यम् अपश्यत्. अत्र हास्यम् इत्युक्ते मुखम् इति अर्थः. अर्जुनः किं करोति? तं शुनकं पश्यति. शुनकं दृष्ट्वा विस्मितः, आश्चर्यचकितः भवति. किमर्थं? शरमोचनार्थं यः शरप्रयोगं कृतवान् सः एव तान् शरान् निष्कासयेत्. अतः तादृशं शरमोचनप्रवीणम् अन्विष्यन्, किं by searching, अन्विष्यन् भ्रातृभिः सह, स्वसहोदरैः सह अविरतं निरन्तरं शरं प्रयुञ्जानं, शरप्रयोगं कुर्वन्तं एकलव्यं सः पश्यति. अपश्यत् इति लङ्लकाररूपम्. अत्र कथं दृष्ट्वा किं करोति? को भवान्, हू आर् यू इत्यपृच्छत्
च स तु निषादाधिपतेः सुतः धनुर्वेदे कृतपरिश्रमः द्रोणशिष्योऽहम् इत्यवदत्। किं वदति तदा एकलव्यः? अहं निषादाधिपतेः सुतः अस्मि, धनुर्वेदे कृतपरिश्रमः, परिश्रमं कुर्वन् अस्मि अहम्, अतः पुनश्च कीदृशः अस्मि? द्रोणस्य शिष्यः, द्रोणशिष्योऽहम् इत्यपि सः वदति। प्रथमम् अर्जुनः आश्चर्यचकितः कथं? तस्य शरप्रयोगेन सः आश्चर्यचकितः, अपि च he was releasing the arrows constantly, अविरतं निरन्तरं सः किं शरप्रयोगं कुर्वन् आसीत्। तादृशं दृष्ट्वा he asked, who are you इति। तदा सः वदति, I am the son of hunter king and one who puts efforts in archery and disciple of Drona इति सः वदति। एकलव्यः स्वस्य परिचयं सः एवं रूपेण करोति। एतत् श्रुत्वा किं भवति? अर्जुनः पुनः तत्सहोदराः अपि आश्चर्यचकिताः भवन्ति। तदाकर्ण्य विस्मिताः सर्वे प्रतिनिवृत्य सर्वम् उदन्तं द्रोणाय गुरवे निवेदयामासुः। तदाकर्ण्य, तत् आकर्ण्य इत्यत्र लबन्तं, विस्मिताः सर्वे भ्रातरः विस्मिताः अभवन्। किं कुर्वन्ति ततः? प्रतिनिवृत्य पुनः गुरुकुलं गच्छन्ति। सर्वम् उदन्तं, तत्र पूर्वस्मिन् पाठे अस्माभिः ज्ञातं यत् वृत्तान्तः इत्यस्य पर्यायपदं भवति उदन्तः इति। अत्र सर्वं वृत्तान्तं, सर्वम् उदन्तं कं निवेदयन्ति? द्रोणं, द्रोणाय गुरवे निवेदयामासुः। After by listening to his Ekalavya's words, all of them returned and told entire incident to the Guru Drona. Nivedayamasuhu. Atra nivedayamasa, nivedayamasatuhu, nivedayamasuhu iti लिट्लकारः भवति। अर्जुनस्तु रहसि द्रोणसन्निधिमागत्य गुरो तत्र भवता तु त्वां लोकोत्तरं धनुर्धरं करिष्यामि इत्यभिहितम्। इदानीं पुनः किं करोति अर्जुनः? द्रोणं स्मारयति। किमिति स्मारयति? ओ गुरो, you told me that I will make you the best archer in this world. परन्तु इदानीं तु अरण्ये भवदन्तेवासि मत्तोपि अस्त्रविद्याकुशलतरः एकलव्यः निवसति। कथमेतत् इति अपृच्छत्। किं वदति? भवान् एवं वचनं दत्तवान्, परम् इदानीं भवतः एव अन्तेवासी, अन्तेवासी इत्युक्ते शिष्यः इति अर्थः। मत्तः मम अपेक्षया अस्त्रविद्यायां कुशलतरः अस्ति। अत्र उभयोः कश्चन श्रेष्ठः इति यदा वक्तुं वदामः तदानीं कुशलतरः इति प्रयोगः भवति। एकलव्यः निवसति, भवतः शिष्यः एव तत्र निवसति, सः अपि अस्त्रविद्यायां मत्तः मम अपेक्षया कुशलः अस्ति इति वदति। एंड तत् कथम् एवं सञ्जातम् इति सः द्रोणं गुरुं प्रश्नं करोति। द्रोणस्तु मुहूर्तं विचार्य अर्जुनेन सह वनम् अगच्छत्। So after hearing Arjuna's words, Drona thought for a moment and he went along with Arjuna to the forest. तत्र किं भवति? इदानीं सः अर्जुनेन सह वनं गच्छति। तत्र सः किं पश्यति?
तत्र स्वाकृतिविराजितप्रतिमायाः पुरतः अस्त्रविद्याभ्यासनिरतम् एकलव्यम् अपश्यत्। सः एकलव्यं पश्यति। एकलव्यः किं कुर्वन् आसीत्? सः अस्त्रविद्याभ्यासं निरन्तरं तत्र अस्त्रविद्याभ्यासे निरतम् एकलव्यं सः पश्यति। कथं सः अस्त्रविद्याभ्यासं कुर्वन् आसीत्? द्रोणस्य मूर्तिं कृत्वा तस्य पुरतः एव सः अस्त्रविद्याभ्यासं कुर्वन् आसीत्। सः तु आयान्तं द्रोणम् अवलोक्य तम् उपसङ्गम्य शिरसा प्रणम्य अर्घ्यपाद्यादिभिः आराधयामास। पुनः किं करोति इदानीम्? एकलव्यः अपि गुरुं द्रोणं पश्यति। एवम् आगतम्, आयान्तम् इति आगतम् अथवा आगच्छन्तं द्रोणम् अवलोक्य, द्रोणं दृष्ट्वा तम् उपसङ्गम्य, द्रोणम् उपसङ्गम्य तस्य समीपं गत्वा शिरसा प्रणम्य, सः शिरसा तं नमस्कृत्य अर्घ्यपाद्यादिभिः, अर्घ्यं पाद्यम् इत्यादिभिः सह द्रोणम् आराधयामास। द्रोणं सः पूजयति। After seeing Drona, he went near Drona and saluted and worshipped him with arghya and padya. तदा किं भवति? द्रोणस्तु प्रीतमनाः, सः बहु सन्तुष्टः। Being pleased, he said, यदि मे शिष्योसि तर्हि गुरुदक्षिणां देहि इत्यब्रवीत्. If you are my disciple, then give me my gurudakshina iti saha ekalavyam pृच्छति. तदा एकलव्यः किं वदति? किं प्रदास्यामि? आज्ञापयत्वाचार्यः इति सः आलोचनं न करोति। तर्हि गुरुदक्षिणा चेत् किं ददामि, किं दास्यामि इति गुरुः आज्ञापयतु। आचार्य भवान् आज्ञापयतु, प्लीज ऑर्डर what I have to give as a gurudakshina इति पृच्छति। नहि किञ्चित् गुरवे अदेयम् इति भक्तिनम्रः एकलव्यः प्राञ्जलिः निवेदयामास। There is nothing which is not to be given to the teacher इति सः एकलव्यः एवं गुरुं द्रोणमुक्त्वा folding his hands with devotion, pranjalihi, holding hands and with devotion, bhaktinamraha, he said to Drona, तः किं दास्यामि इति आचार्यः भवानेव माम् आज्ञापयतु इति सः पृच्छति। तदानीं गुरुः एकलव्यः द्रोणाचार्यः किं वदति? तव दक्षिणा हस्ताङ्गुष्ठं गुरुदक्षिणार्थं देहि इति द्रोणः सुदारुणम् अगदत्। गदति इति लट्लकाररूपम्, अगदत् इति लङ्लकारः, वदति इत्येव अर्थः। तर्हि किं पृच्छति द्रोणः? अस्तु, अहम् आज्ञां करोमि, तद्वत् पालयतु इत्युक्त्वा सः दक्षिणहस्तस्य अङ्गुष्ठं गुरुदक्षिणारूपेण ददातु इति कठोररूपेण सः वदति। अत्र सुदारुणम् इत्यत्र कठोरम् इति भवेत्। कठोररूपेण सः किं वदति? एकलव्यं, प्लीज गिव युवर राइट थंब एज गुरुदक्षिणा इति सः शिष्यं वदति। द्रोणस्य तादृशं वचनं श्रुत्वा, आफ्टर हियरिंग दीस् वर्ड्स फ्रॉम द्रोण, आत्मनः प्रतिज्ञां रक्षन् एकलव्यः मुदा दक्षिणकराङ्गुष्ठं छित्त्वा द्रोणाय प्रादात्।
After hearing Drona's words, Ekalavya cut his right thumb. Dakshina kara, kara hasta iti paryayapadam. Karangushtam. He cut his right thumb with happiness. Chitva muda, with happiness, and he gave it to Drona in order to protect his promise. Pratijñam rakshan, to protect his promise, he cut his right thumb and gave it to Dronacharya. Ekalavyasya tadrishim veerabhaktim vilokya sarve vismitaha abhavan. Etadrisham tasya gurubhaktim दृष्ट्वा सर्वेपि आश्चर्यचकिताः अभवन्. देवाश्च तस्योपरि कुसुमवृष्टिम् अवर्षन्. कुसुम पुष्पम् इति अर्थः. देवाः अपि एतं सन्दर्भम् अथवा एतां घटनां विलोक्य किं कृतवन्तः? They showed the rain of flowers on him. ततः सः पूर्ववत् शरान् मोक्तुम् असमर्थः अभवत्. तथा तत्र आर्चरी मध्ये किं भवति? अंगुष्ठः अपेक्षितः एव भवति. अतः यदा सः गुरुदक्षिणारूपेण दक्षिणहस्तस्य अंगुष्ठं दत्तवान्, ततः सः शरप्रयोगं कर्तुं पूर्वं यथा समर्थः आसीत् तथा समर्थः अधुना नास्ति इति अत्र उक्तम् अस्ति. Then he became incapable of releasing the arrows as he was doing before. ततः किं भवत् इति एवं कथा समाप्ता अस्ति. तत्र श्लोकः कश्चन दत्तः अस्ति. किम् अस्ति तत्र? एकमेवाक्षरं यस्तु गुरुः शिष्यं प्रबोधयेत् पृथिव्यां नास्ति तद्द्रव्यं यद्दत्त्वा चानृणी भवेत् इति. अत्र यः कोऽपि किं पदविभागं कर्तुम् इच्छति चेत् हस्तम् उत्तोलयन्तु. विद्या भगिनी. एकम् एव अक्षरं यः तु गुरुः शिष्यं प्रबोधयेत् पृथिव्यां न अस्ति तत् द्रव्यं यत् दत्त्वा सम्यक् अस्ति. यत् दत्त्वा च ऋणी भवेत्. अनृणी भवेत्. सम्यक्, धन्यवादः भगिनी. अस्तु, अग्रे पद्मावती भगिनी, will you try to do the अन्वय? So first find the what kriyapada. Prabodhayet. Can't hear you properly, Bhagini. Can you little louder? Yes, madam, now you can hear me. It is too low. I have put the maximum. Can you hear me now? Yes, Bhagini. Yes, now I can hear you. क्रियापदं प्रबोधयेत् यः गुरुः एकमेव अक्षरं शिष्यं प्रबोधयेत्. ओके, तत्
न अस्ति इस् द नेक्स्ट क्रियापदम्. ओके, सो हा हा that is na asti. Okay, tat dravyam yat datva cha andruni bhavet. तद्द्रव्यं कुत्र नास्ति? tat dravyam na पृथिव्यां नास्ति. सम्यक्, तद्द्रव्यं पृथिव्यां नास्ति, यद् दत्वा अण्ड्रणी च भवेत् इति. धन्यवादः. धन्यवादः भगिनी. यः गुरुः शिष्यम् एकमेव अक्षरं तु प्रबोधयेत् तद्द्रव्यं पृथिव्यां नास्ति, यद् दत्वा च अनृणी भवेत् इति अत्र अन्वयः. अत्र आहत्य किं वक्तुम् अनेन श्लोकेन किं ज्ञायते इति चेत्, यः गुरुः एकमेव अक्षरम् अस्मान् बोधयति चेदपि तस्य किं दक्षिणारूपेण अथवा तस्य दक्षिणारूपेण दातुम् अथवा यत्किञ्चित् दत्वा ततः तस्मात् ऋणात् मोचनं तस्मात् तं ऋणं परिहर्तुं किमपि वस्तु अस्ति वा इति चेत् तादृशं वस्तु नास्ति इति अयं श्लोकस्य सारः भवति. तत्र अस्तु, अन्वयार्थं पश्यामः. यः गुरुः, गुरुः आचार्यः इति, यः आचार्यः छात्रं शिष्यम् अन्तेवासिनम् एकमेवाक्षरम्, एकमेव अक्षरम्, अक्षरं वर्णं लेटर् अथवा यत्किञ्चित् यः पाठयति, प्रबोधयेत् शिक्षयेत् उपदिशेत् पाठयेत्, तद्द्रव्यं तद्वित्तम्. तत्र द्रव्यशब्दस्य पर्यायपदानि ज्ञातवन्तः. द्रव्यं वित्तं स्वापतेयं रिक्तं रिक्तम् इत्यादि रूपेण यत्किञ्चित् वयम् उपयोक्तुं शक्नुमः. तद्द्रव्यं पृथिव्यां नास्ति, पृथिव्यां भूमौ वसुन्धरायां भूमौ नास्ति, न विद्यते. यद् दत्वा यद् अर्पयित्वा वयं ऋणमुक्तः सः यः शिष्यः ऋणमुक्तः भवेत् इति एवम् अन्वयार्थः अस्ति. तर्हि तात्पर्यम् एकवारं पश्यामः. एकमेवाक्षरं यस्तु गुरुः शिष्यं प्रबोधयेत् पृथिव्यां नास्ति तद्द्रव्यं यद्दत्वा चानृणी भवेत्. किमस्ति? गुरुः यः कोऽपि अस्मान् पाठयति, एकमेव अक्षरं वा पाठयतु अथवा बहु शास्त्रादिकं वा पाठयतु, एवं यः अस्मान् पाठयति, अस्मान् बोधयति, तत् श्रेयः भवति. तेन वयं श्रेयः प्राप्नुमः. पृथिव्यां किमपि तादृशं धनं नास्ति. यः गुरुः अस्मान् बोधितवान् तस्मै दातुम् अस्माकं समीपे किं तादृशं वस्तु नास्ति येन वयं ऋणमुक्ताः भवेम. यद् दत्वा यद् गुरवे समर्प्य वयं ऋणमुक्ताः भवेम इति चिन्तयामः चेत् तादृशं वस्तु अथवा धनं लोके नास्ति इति अस्य श्लोकस्य अर्थः. अधुना तत्र व्याकरणविशेषान् वयं पश्यामः. एकेपि वक्तुम् इच्छन्ति चेत् यू केन् रेज योर हैंड. जयराम महोदय.
Ma'am, yes. So ekam. ma'am, aham. Ma'am, what is apurayat? Ma'am, that when the Ekalavya and the that he put some arrows in the dog's mouth and then did the blood come out, ma'am? Yes, obviously. Obviously, so the dog was hurt, right? So the blood came. Any other question? Okay. Malini Bhagini. Ekam ityasya व्याकरणंशं वक्तुं प्रयत्नं करोतु. तदस्ति नपुंसकलिङ्गं एकवचने प्रथमा विभक्ति एकवचन शब्दमस्ति. कः अन्तः? मकारान्तं भवति वा भविष्यति वा? अकारान्तः. अकारान्तः एकः अस्तु भगिनि. एकम् इति एव तु न च एतानि अव्ययानि सन्ति. सम्यक्. अक्षरम् अकारान्तः पुल्लिङ्गः पुल्लिङ्गः नास्ति नपुंसकलिङ्गः प्रथमा विभक्ति एकवचनम् अस्ति. अक्षरम् अत्र एकम् अक्षरम् इत्यत्र किम् अस्ति? विशेष्य विशेषण भावः अस्ति. तर्हि किं भवति? नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनमेव भविष्यति. द्वितीया विभक्ति एकवचनम्. अस्तु भगिनि. अस्तु, धन्यवादः. धन्यवादः भगिनि. नेक्स्ट पद्मावती भगिनी. यः यत् दकारान्तः यद् सर्वनामशब्दः पुंलिङ्गः प्रथमा विभक्तिः एकवचनं. सम्यक्. गुरुः. उकारान्तः पुंलिङ्गः गुरुशब्दः प्रथमा विभक्तिः एकवचनं. सम्यक्, धन्यवादः भगिनी. धन्यवादः. अत्र श्लोके अक्षरम् इति विशेष्यम् अस्ति. अक्षरशब्दस्य विशेषणं भवति एकं, वन लेटर् इति एवं विशेष्यविशेषणम्. अतः विशेष्यविशेषणस्य नियमं वयं जानीमः इति चिन्तयामि. यल्लिङ्गं यद्वचनं या विभक्तिः या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि इति काचित् कारिका अस्ति. विशेष्यस्य यत् लिङ्गं यद्वचनं या विभक्तिः भवति तदेव लिङ्गं वचनं विभक्तिः विशेषणस्यापि भवति. उदाहरणार्थम् अत्र अक्षरमिति विशेष्यम् अस्ति. तस्य विशेषणम् अस्ति एकम् इति. एवमेव वस्त्रम् इति स्वीकुर्मः चेत् वस्त्रस्य इति षष्ठी एकवचनम् अस्ति. तर्हि तस्य विशेषणं रक्त इति विशेषणं चेत् रक्तस्य वस्त्रस्य, नीलस्य वस्त्रस्य इत्येवं विशेष्यस्य लिङ्गवचनविभक्तिं विशेषणम् अनुसरति इति नियमः अस्ति. अतः अत्र एकम् अक्षरम् इत्युभयोः समान लिङ्गवचनविभक्तिः भवति. अग्रे नलिनी भगिनी. नमस्ते भगिनि. नमस्ते. शिष्यम् अकारान्तः पुल्लिङ्गः शिष्यशब्दः प्रथमा विभक्ति एकवचनं. हियर् द्वितीया विभक्ति. हाँ, सम्यक्. प्रबोधयेत्. प्रबोधयेत् इस् क्रियापदं. विधिलिङ्ग विधिलिङ्ग वा? सम्यक्. अत्र उपसर्गः कः? प्रा उपसर्गः बुद् धातु अनन्तरं या अस्ति निजन्तरूपं. सम्यक्. परस्मैपद. धन्यवादः. परस्मैपदं
प्रथमपुरुष एकवचनरूपम्। प्रकाश मोहिनी भगिनी। पृथिव्यां। पृथिव्या is आकारांत स्त्रीलिंग, द्वितीया विभक्ति एक वचन। तत्र पूर्वं भूः अथवा भूमिः इत्यस्य किं दृष्टवन्तः वयं? पर्यायपदानि दृष्टवन्तः। तत्र किम् आसीत्? पृथिवी। पृथिवी इति शब्दः। तर्हि आकारान्तः वा ईकारान्तः वा? पृथ्वी इकारान्तः। देन् पृथिव्यां सप्तमी। सम्यक्। सप्तमी क्षम्यताम्, ईकारान्तः स्त्रीलिङ्गः। ईकारान्तः स्त्रीलिङ्गः, पृथिवी शब्दः, सप्तमी एकवचनम्। अस्ति। लता भगिनी, अस्ति इत्यस्य असभुवि इति धातोः प्रथमपुरुष एकवचनम् अस्ति। सम्यक्। लट्लकारः प्रथमपुरुष एकवचनं। तद्। लता भगिनी। आम्, तदिति अव्ययं वा? न, सारी, दकारान्त पुल्लिङ्ग शब्दस्य पञ्चमी तत् तद्दिति भवति। आम्, तद् द्रव्यम् इति द्रव्यस्य विशेषणं तत् इति। तदानीं किं भवति? द्रव्यम् इति नपुंसकलिङ्गः। आम् आम्। तर्हि अतः पञ्चमी पञ्चमी न, पञ्चमी कथं? न यद् तद् इति। आमामां, द्रव्यम् इति नपुंसकलिङ्गे, अतः तद् तद् इति प्रथमा विभक्ति एकवचनं। तत्ते तानि इति। तथा तद् इति। धन्यवादः भगिनी। भुवनेश्वरी भगिनी। ओके, भुवनेश्वरी भगिनी। ओके, दिविजा भगिनी। ओके, भुवनेश्वरी भगिनी, यस यू कैन टेल। ओके, आदित्यन। द्रव्यं नपुंसकलिङ्गम् एकवचनं। द्रव्यं शब्दस्य द्रव्यशब्दः नपुंसकलिङ्गम् एकवचनं, प्रथमा विभक्ति। सम्यक्। यद् यत् यत् सकारान्त नपुंसकलिङ्गः एकवचनं, प्रथमा विभक्ति। अस्तु। यथा तत् शब्दः तद्वत् यत् शब्दः अपि भवति। दकारान्तः नपुंसकलिङ्गः, यत् शब्दः प्रथमा विभक्ति एकवचनं। दत्वा। दत्वा त्वा प्रत्ययः। धातुः कः? दा धातुः। सम्यक्। दा धातुः। दा धातुः, त्वा प्रत्ययः। अनृणी इत्यत्र समासः अस्ति, तद् अहमेव वदामि। न ऋणि अनृणी इति नञ् समासः। नेक्स्ट वन, भवेत्। क्रियापदं भूशब्दः। भूशब्दः वा धातुः वा? धातुः। भूधातोः भवेत् एकवचनं,
भवेत् प्रथमा विभक्ति लकारं भवेत् भवेयुः भवेत् विधिलिङ्ग् लकारः विधिलिङ्ग् लकारः सम्यक् अस्तु। धन्यवादः महोदय धन्योऽस्मि दासन् अत्र यदा वयं धातो अथवा धातुरूपस्य व्याकरणविशेषं वदामः तदानीं प्रथमपुरुषः इति प्रयोगं कुर्मः न तु विभक्तिः पुनः तत्र लकारः अपि लकारस्य कः लकारः इत्यपि सूचनीयं भवति एवं सुबन्तानां चेत् तत्र किं लिङ्गं कः अन्तः पुनः कीदृशशब्दः विभक्तिवचनम् एवं तत्र क्रमः भवति इदानीं प्रश्नानां कृते अवकाशः प्रश्नाः सन्ति चेत् एकवारं I will lower all your hands and later you can, if you have any questions, you can raise your hand. प्रश्नाः सन्ति चेत् प्रष्टुम् अर्हन्ति. Yes, दिविजा भगिनी. महोदये प्रथमे पृष्ठे एकं वाक्यमस्ति गुरुः अर्जुनस्य धनुर्वेदे परमं प्रावीण्यं वीक्ष्य अतितरां प्रीतः अवदत्. अत्र अतितरां कस्य विशेषणम् अस्ति? विशेषणम् अस्ति न वा? प्रथमं प्रश्नः न विशेषणम् इति वयं वक्तुं न शक्नुमः. कथम् इति चेत् सः सन्तोषस्य एवं अतिसन्तुष्टः इति यथा वदामः तथा अत्र अस्ति. So in the upcoming slide there was a word which also had kushaltara. So is it not the same as this atitara? So atitara means so first I will explain the kushalatara. So among Arjuna and other shishyas, Ekalavya was a very expert. So to mention that there the expertise to mention that they have used kushalatara. So here atitaram ativa santushtah or atyantam santosham anubhutavan, to mention that atishayokti means not atishayokti, to mention how much he was happy, to mention that here atitaram is used. So is it not the visheshana of preetah, atitaram preetah? Not because, like that. Okay. So is it an avyaya? Matlab, what is it? I just want to know that. Tarap tamapiti pratyayah bhavati tatra. यदा एतद् विषये अग्रिमकक्षायां वयम् इतोपि विस्तरेण ज्ञास्यामः. सद्यः एतावत् भवतु. In the next class I will explain. Okay, thank you. Okay. Nalini Bhagini. Namaste Bhagini. Namaste. Parinatan yatra parinata word is there. What is yes. Parinata he was expert or he learned himself. Okay, Parinatan akarot. He made all them expert in the knowledge. Iti. What is the word Parinata? Stealing a word there? Parinat. No. Parinatan. Tan. Shishyan. Shishyan ityatra anvayah. It is Shabdam. Yes. Parinata is Pullinga Shabda. Oh, okay. Parinatan is what vibhakti? Dvitiya vibhakti bahuvachan. One more thing.
Swakriti Visha Swakritim. Swakritim Vishajita. That word, how to split? Swakriti. Swakriti Virajita Pratimayaha. अस्तु धन्यवादः. Okay. धन्यवादः भगिनी. सुब्रमण्यन महोदय. नमस्कारः. नमस्ते. Such a Dronaha. What is the significance of cha in this situation? Sa Dronaha. Sa is Visheshanam. Such a Dronaha. Okay. So after when he accepted the Kauravas and Pandavas as Shishyas, Saha, who he was accepted as them as Shishya. Tadrishaha Dronaha, such a Dronaha. To mention there, cha word is used here. Tadrishaha, such a Dronaha. इति. अत्र केवलम् अव्ययं कदाचित् अव्ययं किं भवति श्लोकेषु पादपूरणार्थम् इति भवति. कदाचित् तेषामेव विशिष्टाः अर्थाः अपि भवन्ति. फॉर एग्जांपल एव इति अस्ति. एव we use usually whenever it is निश्चयार्थे एव इति अव्ययस्य उपयोगः. Yes. He only, he himself, like that. Yes. But here yes. cha is Padapurnam api nahi. पादपूरणं नास्ति अत्र. अत्र तु तादृशः द्रोणः इति हि द्रोण इति उपयोक्तुमेव स च द्रोणः इति तथा प्रयोगः अस्ति. One more, excuse me. The father, name of father of Ekalavya, Dhanusha. Dhanuhu is bow. धनुष शब्दः. Yes. शाह कहाँ से आता है? धनुषः. धनुषः इति षष्ठी एकवचनम्. Okay. Thank you. धन्यवादः महोदय. शकारान्त शब्दान् अपि वयम् अग्रे पठिष्यामः. तदानीं रूपाणि अपि स्पष्टानि भवन्ति. सरिता भगिनी. I want to ask about the examination. Can we directly give a paper 3 without doing, can we directly do level 3 without doing level 2 for the Sabha exam? Maybe the levels are compulsory, I think, Bhagini. Previous levels are compulsory, I think. Okay, so first we have to register for the second level, complete that, and then we can register for the third level. Third level, yes, sir. And secondly, I want to ask, what is the pattern of online exam? Can you? Regarding this, I'm not aware of that, Bhagini. I'll just check with the, or you can check with the Sabha, and you can get the details from there itself. Okay, thank you. धन्यवादः. सुब्बलक्ष्मी भगिनी. नमस्कारः महोदय. नमस्ते. तत्र प्रीतमनाः अस्ति वाक्ये. प्रीतमनाः इत्युक्ते सन्तोषमनः. किन्तु मनः मनसि मनांसि खलु. अत्र मनाः अस्ति, समासे अस्ति वा? तद्विषये अपि अग्रे वयं ज्ञास्यामः भगिनी. अग्रिमकक्षायां ज्ञास्यामः. नेक्स्ट वन. पुनः अदेयम् अस्ति वाक्ये. अदेयम् इत्युक्ते लकारः वा कृदन्तशब्दः वा? तत्रापि समासः अस्ति. न देयम् अदेयम् इति नन् समासः. अस्तु, धन्यवादः. धन्यवादः. रविशंकर महोदय. हरि ओम. हरि ओम. वर्तमानकाल, भूतकाल, भविष्यकाल. Normally we call lut, lit, lut. But if you say lit, is it some other gana or same?
What did not get the question properly, ma'am. No, Vartamana Kala, Lat Lakara, Bhuta Kala, Lit Lakara is also called as Lang Lakara. And similarly, Bhavishya Kala, it's Lut, but next Gana is a Vrit. So mostly you are saying only Lang and Vrit. Is the Gana different? I'm asking. Like they have So, 1 to 10 Gana, no? Or is it yeah, the same? no, ganas are different and the lakaras are different, Mahodaya. So there are 10 ganas. So in each gana, some dhatus are there. For each dhatu, dasha lakara, 10 lakaras are there. So they are divided according to the kala, Vartamana kala, Bhuta kala and Bhavishyat kala. Hope you get the answer. Okay, Agre, Vidya Bhagini. Namaste, Bahini. I Namaste. have one or two doubts. Somebody was asking for Atitaram, no? So I was just thinking, Pritaha is the verb in that sentence? तत्र त प्रत्ययः भवति प्रीतः इत्यत्र प्रीतः वर्ब क्रियापदम् अस्ति वा प्रीतः तद्वाक्ये द्रोणः प्रीतः इति शक्यते. So Atitaram is then if it is it can we call it adverb? It is telling more Atitaram. It will become adverb, isn't it? Can we say that it cannot be called as adjective? So I'm asking whether it can be an adverb. भवितुमर्हति. एतद्विषये अग्रिमकक्षायां चर्चां कुर्मः. Astu, and then they are using amasa suddenly. So why that change? Because of the lakara. So basically the Bhutakala has 3 categories. One is sudden, it is happened day or next day or previous day. So the Bheda is there. Lang lit, Parokshe lit, we say. So Parokshe lit, which we did not see anything. In those incident, we use lit lakara. Okay, very old incidents. Yes. Oh no, but it can't be say like here Pranjalir Anivedaya Daya like that we cannot say Pranjalir Anivedayam. No. The proper rupas are there, forms are there. We have to use that only. Why I'm asking you while talking also, should we use amasa sentences like that only, or we can use this ordinary Bhavishyat Kala, apathan? Apathan we can use, Bhagini. For normally very old things, when we say, should we say apatayamasa, something like that, or apathan is itself enough? When we are talking about... Apathan is enough, Bhagini. Apathan is enough. Astu, dhanyavad. धन्यवादाः. गोपाल कृष्ण महोदय. Namaste, Bhagini. Namaste. The last, that is the second level, we were taught that wherever this cha conjunction is coming, see Rama, Lakshmana, cha. The cha comes only afterwards, means in the end only, when you put so many words, the end, the cha has to be there. But now here in this, in the screen, sa cha dronaha. That cha is coming after that. In the previous lesson also I have noticed similar cha coming in the front. So what is that difference? Or how do we understand that difference between what was taught last year and what we are learning now? Okay, regarding this, we will discuss in the next class, Mahodaya. Okay, dhanyavadah. Okay, dhanyavadah. Last question, Jyotsna Bhagini.
नमस्ते महोदये। सरिता भगिनी पृष्टवती द्वितीयस्तरस्य परीक्षा न दीयते चेत् एतत् स्तरस्य परीक्षा लिखितुं शक्नोमि वा इति। प्रथमवर्गे अहं पृष्टवती महोदयं, सः उक्तवान् अहं लिखितुं शक्नुमः इति, वयं लेखितुं शक्नुमः इति। तद्विषये यदि कोऽपि क्लेशः अस्ति चेत् अहमपि ज्ञातुमिच्छामि। किमर्थम् अहं मम प्रथमवारम् एतस्मिन् वर्गे उपस्थितम्, अहमपि न स्वीकृतवती। तत्र एकं सभा, तत्र दूरवाणीसङ्ख्या तु दत्ता अस्ति, तत्र डैरेक्ट् यू केन् काल् देम् एण्ड् यू केन् गेट् द डीटेल्स् भगिनि। अदर्वैस् ऐ विल् ट्रै टु कृपया यदि भवती उत्तरदायित्वं नेतुं शक्नोति चेत्। अस्तु, कदाचित् भवद्भिः अपि तत्र किं प्रयासः करणीयः भवति। ऐ विल् ट्रै। कुत्र अस्ति अङ्कः तत्र तस्य? इन् द कोर्स् पेज् इट् इस् कोर्स् पेज् मध्ये। अस्तु अस्तु, धन्यवादः। अस्तु, धन्यवादः। तर्हि अग्रे ये विषयाः सन्ति तत्र इतोपि अमरपङ्क्तयः अपि पठनीयाः अस्माभिः। तत् पुनः संशयाः तेषामपि तत्र अग्रिम कक्षायां वयं चर्चां कुर्मः। अधुना समापयामः। धन्यवादः। तत्र पूर्वतन तृतीय विक्रमस्य औदार्यम् इति पाठस्य प्रश्नानाम् उत्तरं यदि न लिखितवन्तः अद्य लिखन्तु। श्वः अभ्यन्तरे तथा तत्र की आन्सर् तत्र अपलोड् क्रियते। धन्यवादाः। राम राम। राम राम।